नमः गुरुभ्यः शंकरशारदाभ्यां नमः। साहित्यशास्त्रम् अधीतिभ्यः सर्वेभ्यः शुभं जनज्ञे। वयं सुललितं महाकवि कालिदास प्रणीतं कुमारसम्भवं तत्रत्यं पंचमं सर्गम् अधीयानः स्मः। गतश्लोकेन यादृशी पार्वती अस्माभिः श्रुता सैव पार्वती किंचित् अग्रे कविना कल्पिता वर्तते, वर्णिता वर्तते। सा पार्वती एवं भूतया तपस्यया तदानीन्तन समयं दुःखप्रदं कष्टप्रदं यापितवती, या च दुःखितेऽपि पक्षिविशेषेऽपि दयाभावं प्रदर्शितवती। एवम् आसीत्। सैव पार्वती इदानीं कविना उत्प्रेक्षिता वर्तते। वयम् इममेव प्रसङ्गम् अद्यतनश्लोकेन ज्ञास्यामः। स च श्लोकः भवति। मुखेन सापद्मसुगन्धिना निशी प्रवेपमानाधरपत्रशोभिना तुषारवृष्टिक्षतपद्मसम्पदां सरोजसन्धानमिवाकरोदपां सरोजसन्धानमिवाकरोदपां सरोजसन्धानम् अपां सरोजसन्धानम् अकरोत् एव। इदानीं पदच्छेदः भवति। मुखेन सा पद्मसुगन्धिना निशि प्रवीपमानाधरपत्रशोभिना इति तुषारवृष्टिक्षतपद्मसम्पदाम् अपां सरोजसन्धानम् इव अकरोत्। एवं विद्यमानानि पदानि छिद्यन्ते, विच्छिद्यन्ते। एवं अधुना एतेषां पदानां परिचयः क्रियते मुखेन। मुखमिति अकारान्तः नपुंसक लिंगः शब्दः तृतीया विभक्तौ एकवचने मुखेन। शरीरावयव इति शरीरस्य आद्यः अवयवः मुखम् इति। आननं वदनम् हास्यम् इति पर्यायः मुखेन। सा पार्वती ज्ञापकं पदमिदं तत्शब्दस्य स्त्रीलिंगे प्रथमा विभक्तौ एकवचने। पद्म सुगंधिना, पद्म सुगंधि इति प्रकृतिः भवति। पद्म सुगंधिः पद्मम् इति शब्दः नपुंसक लिंगे भवति, किन्तु पुंसि अपि पुरुषलिंगेपि पुल्लिंगेपि प्रयोगः दृश्यते। अतः वापुंसि इति सूत्रेण खलु। अतः पद्मः पद्मम् एवं स्त्रीलिंगं विहाय पुल्लिंगे नपुंसकलिंगे पद्म शब्दः प्रचलति। सुगंधि सुगंधिना इति वर्तते। शोभनः गन्धः यस्य सः यस्य तत् सुगंधि। एवं पद्म सुगंधि इति पदं भवति। पद्म सदृशं सुगंधि शोभन गंधयुक्तम्। पद्म सुगंधि इति पदं भवति। सुगंधि इत्यत्र गंध धातु गंध शब्दात् अणिनि प्रत्ययः। अणिनि अपि न क्रियते। गंध अत्र समासः क्रियते। पद्म शोभनः गंधः यस्य तत् पद्म सुगंधि। एवं इनि प्रत्ययः क्रियते। विद्यार्थी शब्दवत् भवति पदं पद्म सुगंधि पद्म सुगंधिनी पद्म सुगंधीन। एवं तृतीया विभक्तौ एकवचने पद्म सुगंधिना मुखेन। एवं निशि निशब्दः एतादृशः शब्दः
शकारान्तः शकारान्तः स्त्रीलिङ्गकः भवति निश निशा इति आकारान्तः शब्दः रमा शब्दः निश इति शब्दः रात्रिवाचकः निश निशौ निशः सरित् शब्दवत् सप्तमी विभक्तौ एकवचने निशि रात्रौ इत्यर्थः प्रवेपमानाधरपत्रशोभिना प्रवेपमान इति एकः शब्दः अधरः इत्येकः शब्दः पत्रम् इत्येकः शब्दः शोभिना इत्येकः समस्तं पदं वर्तते अतः प्रवेपमानः प्र उपसर्ग पूर्वः विप्रिकम्पने धातोः सानच् प्रत्ययः क्रियते धातुरयम् आत्मनेपदी अतः सानच् प्रत्ययः प्रवेपमानः इति प्रवेपमानम् अधरः अधरः नाम ओष्ठः ओष्ठः अधरः एव पत्रम् अधरपत्रम् एवं तो प्रवेपमानम् अधरपत्रम् इति प्रवेपमानाधरपत्रम् एवं तेन शोभते इति प्रवेपमानाधरपत्र शोभिन् इति भवति खलु तृतीया विभक्तौ एकवचने शोभिना शोभि शोभीनि शोभि शोभिनी शोभीनि वस्तु वस्तुनि वस्तूनि नपुंसकलिङ्गे भवति शोभि शोभिनी शोभीनि शोभि शोभिनी शोभीनि शोभिना शोभिभ्यां शोभिभिः एवं भवति नपुंसकलिङ्गे वर्तते अतः तो प्रवेपमानाधरपत्र शुभ शुभ धातो णिनि प्रत्ययः शोभिनिति तृतीया विभक्तौ एकवचने प्रवेपमानाधरपत्र शुभ प्रवेपमानाधरपत्र शोभिना पुनः तुषार वृष्टि क्षत पद्म संपदाम अपाम एवं अस्ति अपाम इत्यस्य विशेषणम् तुषार वृष्टि क्षत पद्म संपदाम तुषारः शब्दः हिमकणवाचकः गुरुजी बार बार स्वयं से लेफ्ट हो जा रहे हैं, हम खुद से नहीं लेफ्ट हो रहे हैं। क्या बात है? पता नहीं गुरुजी, अपने आप लेफ्ट हो जा रहे हैं बार बार। नेटवर्क प्रॉब्लम होगा, नेटवर्क प्रॉब्लम। एक बार रिज्वाइन हो जाइए आप ना, आप फिर ज्वाइन करते हैं तो जल्दी से ज्वाइन। नेटवर्क प्रॉब्लम होता है, कोई बात नहीं, है ना। ठीक है। तुषार वृष्टि क्षत पद्म संपदाम अपाम। अप शब्दः नित्यं बहुवचनान्तः जलवाचकः स्त्रीलिंगकः षष्ठी विभक्तौ बहुवचने अपाम इति पदमिदं विशेष्यं वर्तते। आपः अपः अद्भिः अद्भ्यः अद्भ्यः अपाम अप्सु एवं अपाम इति षष्ठी बहुवचने जलानाम् इत्यर्थः। पदमिदं विशेष्यं वर्तते, अस्यैव अपाम इति पदस्य विशेषणं षष्ठी बहुवचने वर्तते। किमस्ति? तुषार वृष्टि क्षत पद्म संपदाम्। तुषारः वृष्टिः क्षत पद्म संपदाम् एवं भवति। तुषारस्य तुषारः नाम हिमपातः हिमकणः। रात्रौ शीते शिशिरे ऋतौ किं भवति? भवन्तः विदन्ति जानन्ति वा? तत्र रात्रौ किञ्चित् आर्द्रता भवति वनस्पतिषु खलु। जलकण युक्ता वृष्टिः तुषारः, तुषारस्य वृष्टिः एवं हिन्द्यां कथ्यते कोहरा वृष्टिः तुषार वृष्टिः। किञ्चित् शीतकरः भवति। तुषारस्य हिमस्य वृष्टिः इति। तुषार शब्दः अकारान्तः पुल्लिङ्गः। वृष्टिः इति शब्दः वृषुसेचने वृषुशक्तिसम्बन्धे एतादृशात् धातोः वृष इति धातोः तिन् प्रत्ययेन वृष्टि इति शब्दः भवति। स च शब्दः स्त्रीलिङ्गे
मति शब्दवत् चलति। वृष्टिः, तुषारस्य वृष्टिः। एवं क्षत इति शब्दः पुनः वर्तते क्षणुहिंसायां धातोः त प्रत्ययेन क्षतम् इति पदं भवति। क्षतं, क्षता, क्षतः, एतस्य अर्थः भवति नाशितः इत्यर्थः। पद्म संपदां, पद्मं पद्मानि एव संपदः, पद्म संपदः। पद्मम् इति शब्दः अकारान्तः नपुंसकलिङ्गकः पुल्लिङ्गकः कमलवाचकः। संपद इति शब्दः पदगतौ धातोः क्विप् प्रत्ययेन संपत् इति शब्दः भवति। समुपसर्गपूर्वः पद गतौ धातुः तस्मात् क्विप् प्रत्ययः संपत्। क्विप् प्रत्यान्तः शब्दाः स्त्रीलिङ्गकाः भवन्ति, सरित् शब्दवत् चलन्ति। एवं तुषारस्य वृष्टिः, तुषारवृष्टिः, तुषारवृष्ट्या क्षताः नाशिताः पद्मसंपदः। यासु अपामिति तुषारवृष्टि क्षत पद्म संपदः, तासां तुषारवृष्टि क्षत पद्म संपदाम् अपाम्। एवं भवति। अकरोत् इति डुक्रियकरणे धातोः लङ् लकारे प्रथम पुरुषे एकवचने अकरोत् इति क्रियापदं वर्तते। इव इति पदम् उपमावाचकम्, इति पदम् उपमावाचकम्, साधर्म्यवाचकम्, सादृश्यवाचकम्। सरोजसन्धानम्, सरसि जायते इति सरोजम्, सरोवरे यत् उत्पन्नं भवति तद् भवति सरोजं कमलम् इति। जनेर्डः इति भवति सरस इति शब्दात् ड प्रत्ययः भवति कर्तुः अर्थे सरोजम् इति पदं सिद्ध्यति। तस्य अर्थः कमलं, सरसि जातं सरोजम्। सरोजानां संघट्टनं, संयोजनं, सम्मेलनम् इति। तो समुपसर्ग पूर्वक धा धातोः युट् प्रत्ययेन संधानम्, संधानं नाम परस्पर मेलनम् एवं जाते पद परिचये अधुना विवरणं पश्यामः। मुखेन एवं क्रियते। सा इति कर्ता, अकरोत् इति क्रिया। सा अकरोत्, कर्ता क्रिया, सा अकरोत्। इदानीम् अधिकरणपदं किं वर्तते? निशि। सा निशि सरोजसन्धानम् इति कर्मपदम्, अकरोत् इति क्रियापदम्। एवम् अन्वयः भवति सा निशि सरोजसन्धानम् अकरोत्। एवम् अन्वयः भवति। अन्यः यः भागः अवशिष्टः वर्तते सः अत्रैव अन्तर्धीयते, अत्रैव समावेश्यते। कथं दृश्यते? सा निशि पद्मसुगन्धिना प्रवेपमानाधरपत्रुशोभिना मुखेन तुषारवृष्टिक्षतपद्मसम्पदाम् अपां सरोजसन्धानम् अकरोत् इव। एवम् अत्र अन्वयकरणे क्लेशः नास्ति। सरोजसन्धानम् इति पदं कर्मपदं वर्तते। तस्य कर्मपदस्य सम्बन्धी किं वर्तते? तुषारवृष्टिक्षतपद्मसम्पदाम् अपाम्। करणपदं किं वर्तते? मुखेन, तस्य विशेषणं वर्तते प्रवेपमानाधरपत्रशोभिना इति एकं, प्रवेपमानाधरपत्रशोभिना इति पुनः पद्मसुगन्धिना। एवं सा निशि पद्मपत्रसुगन्धिना प्रवेपमानाधरपत्रशोभिना तुषारवृष्टिक्षतपद्मसम्पदाम् अपां सरोजसन्धानम् अकरोत् इव। एवम् अन्वयः भवति। इदानीं व्याख्यानं
पश्यामः। सा पूर्वोक्ता पार्वती घोर तपस्या करणेन दुर्दिनानि कष्टदायीनि दिनानि यापयन् यापयन्ती तादृशी पार्वती सा इति पदेन विमृश्यते। निशि निशि रात्रौ निशायां पद्म प्रवेपमानाधरपत्रशोभिनः मुखेन पद्मसुगन्धिना मुखेन पद्मवत् कमलवत् सुगन्धि सुगन्धि नाम गन्धयुक्तं तेन सुगन्धिना गन्धयुक्तेन कमलवत् कमलसदृशं गन्धयुक्तेन मुखेन। पुनः मुखस्य विशेषणमस्ति अपरं प्रवेपमानाधरपत्रशोभिना प्रवेपमानं वर्तते अधर रूपं पत्रं कमलपत्रम् इति। प्रवेपमानं नाम कंपमानं वायुना आन्दोल्यमानं वायुः प्रवाति वनस्पतयः सर्वेपि प्रवान्ति सञ्चरन्ति एवं खलु सञ्चालिताः भवन्ति। अतः वायुना प्रवेपमानम् आन्दोल्यमानं किमस्ति अधरपत्रं कमलवत् ओष्ठः इति तेन शोभते शोभा युक्तं भवति किं मुखम्। अतः प्रवेपमानाधरपत्र शोभिना मुखेन। एवं अनन्तरं किं वर्तते प्रवेपमानाधरपत्र शोभिना मुखेन। एतादृशी पार्वती यस्याः मुखं हम समराइज करोमि उक्तस्य वाक्यस्य एतादृशी पार्वती तस्याः मुखं कमलवत् शोभते इति पद्म सुगन्धिना इत्यस्य मुखम्। अपरं च अस्ति विशेषणं प्रवेपमानाधरपत्र शोभिना। प्रवेपमानं यद् भवति कमलदलं पत्रं नाम कमलदलं तद्वत् ओष्ठः शोभते ओष्ठभागः अधरभागः शोभते इति कविः अभिप्रैति। अथ किं वदितुमिच्छति तुषारवृष्टिक्षतपद्मसम्पदाम्। तुषारस्य वृष्टिः कुहरवृष्टिः शिशिरे ऋतौ नाम विलंबिता नाम रात्रिकाले वृष्टिः भवति किन्तु वृष्टिः कीदृशी भवति तुषारवृष्टिः। तत्र सामान्य वृष्टिम् अतिरिच्य केवलम् एषा वृष्टिः शिशिरे ऋतौ भवति शिशिर ऋतौ भवति यत्र हिमपाताः शीतकणाः अधिकाः भवन्ति कुहरा इति कथ्यते खलु कुहरवृष्टिः। एवं तुषारस्य कुहरस्य वृष्टिः वर्षणं तुषारवृष्टिः तया तुषारवृष्ट्या हिमपात वर्षणेन वर्षया एवं क्षताः सन्ति नाशिताः सन्ति पद्मसम्पदाः यासु तुषारवृष्टि कारणेन किं भवति पद्मानि मलिनानि भवन्ति। तुषारवृष्ट्या नाशिताः सन्ति पद्मसम्पदाः पद्मकमलशोभाः यासु नाम जलेषु तासां तुषारवृष्टिक्षतपद्मसम्पदां जला अपां नाम जलानां
जले कमलानि भवन्ति, तानि कमलानि जलेन शोभन्ते, किंतु शिशिरकालिक शीतकर युक्त वृष्टि जलेन तानि कमलानि म्लानानि मलिनानि जातानि। अतः कविः तस्य जलस्य विशेषणतया वदति तुषारवृष्टिक्षतपद्मसम्पदाम् अपाम्। तुषारस्य शीतकणवृष्ट्या क्षताः सन्ति, नाशिताः सन्ति पद्मानां सम्पदः शोभाः, यासु अप्सु ताः आपः तुषारवृष्टिक्षतपद्मसम्पदाः तासां तुषारवृष्टिक्षतपद्मसम्पदाम् अपां जलानां किमस्ति सरोजसन्धानम् इव अकरोत्। सा सरोजसन्धानम् अकरोत् इव स्वमुखपद्मेन कमलरहितस्य जलस्य सरोजसन्धानं सरोज परंपरां सरोजानां कमलानां संधानं नाम संयोजनम् इति सम्मेलनं संघट्टनम् इति अकरोत् इव। मन्ये तस्याः पार्वत्याः मुखम् एवं आसीत् कवि वर्णयितुम् इच्छति। सुनिए, कवि यह कहना चाहता है कि शिशिर ऋतु में जहां पार्वती वास कर रही हैं, तपस्या कर रही हैं, वहां अत्यधिक शिशिर ऋतु है और तुषार वृष्टि होती है, कोहरे की वृष्टि होती है। उस कोहरे की वृष्टि के कारण सरोवर के जो कमल थे वो अति वृष्टि के कारण कोहरा पड़ने से नष्ट हो गए। तो जो सरोवर में जो कमल थे, जो परिगणित थे, उनमें से कुछ कमल तो नष्ट हो गए। ठीक है, तो मानो कवि ये कह रहा है, मानो पार्वती जी का जो मुख था वो कमल सदृश शोभायमान था, कमल सदृश शोभायमान था, और उनका जो मुखस्थ जो ओष्ठ भाग है वो वायु से संचालित जो कमल पत्ती के सदृश शोभायमान था। तो ऐसा उनका मुख था, और उस मुख से कवि ये कहना चाह रहा है जो कोहरे की वृष्टि से नष्ट हो गए हैं या मलिन हो गए हैं कमल, जिस जल के मानो ऐसे कमल रहित जल में क्या है, पार्वती जी अपने मुख से उन सरोजों, उन कमल का संधान कर रही हो। जो सरोज, जो कमल जो हैं मलिन हो गए, ठीक है, विकीर्ण हो गए, तो अपने मुखरूपी पद्म से इतनी शोभायमान हो रही थी मानो है पार्वती जी उन कोहरे की वृष्टि से नष्ट हुए कमलों वाले जल में उस कमल की स्थान की पूर्ति कर रही हूं, यही आशय है। ठीक है, उदाहरण के लिए हम लोक में भी यही देखते हैं कि हमने कुछ पुष्प लिए, कुछ पुष्प लिए मंगाए अर्चनार्थ, अर्चना हेतु, दीवार्चन हेतु। तो घर तक पहुंचते पहुंचते जो पुष्प हैं कुछ उसमें से मलिन होने लगे, दुर्गंधी होने लगे। तो उनमें से हम क्या है, जो मलिन पुष्प है उनको हटा देते हैं, पूजा में नहीं चढ़ाते, और फिर जो आसपास के जो पुष्प होते हैं हम उधर से किसी मंगा करके उसकी हम संख्या पूर्ति कर लेते हैं, करते हैं कि नहीं। तो ऐसे ही कवि वो कहना चाह रहा है कि पार्वती जी का मुख इस प्रकार शोभायमान था और पार्वती जी का जो ओष्ठ भाग इस प्रकार शोभायमान था, साक्षात जो कमल है, जो मुख है वो कमल के सदृश शोभायमान था, और जो ओष्ठ अधर भाग है, अधर अवयव जो है ओष्ठ अवयव, वो वायु से कुछ हिल रहे हैं, हिलजुल रहे हैं, कमल के पत्ते उसके जैसे शोभायमान था, सुगंधित था, उसके जैसे शोभायमान था, और कमल के जैसे मुख जो है सुगंध युक्त था। तो मानो
वो वहां तपस्या कर रही हो और साथ ही अति कोहरे के कारण जिन तालाब के कमल नष्ट हो गए हैं उन कमलों में क्या है संयोजन कर रही हैं, उन कमलों की संख्या पूर्ति कर रही हैं, उस स्थान की पूर्ति कर रही है। कवि क्या, ठीक है, ये तात्पर्य उत्प्रेक्षा है। तो देखिए इदानीम अलंकार दृष्ट्या विमर्शनम कुर्मः, अलंकार दृष्ट्या पदार्थान विमृशामः विमृशमः। अत्र उत्प्रेक्षालंकारः संभावना मतोत्प्रेक्षा प्रकृतस्य परात्मना, यत्र प्रकृतस्य नाम काव्ये प्राकरणिकस्य पदार्थस्य परात्मना अप्राकरणिकेन पदार्थेन सह उपस्थितिः भवति, तत्र उत्प्रेक्षालंकारः भवति। अत्र घटयामः, अत्र प्रकृतं किं वर्तते, अप्रकृतं किं वर्तते। पार्वत्याः देवी मुखं यद् वर्तते प्रकृतं, तस्य देवी मुखस्य प्रकृत पदार्थस्य अप्रकृत पदार्थेन सरोवरस्थ मलिन कमलेन अथवा कमलत्वेन सरोज संधानम इति उत्प्रेक्षः। कविः अप्रकृतस्य पद्मस्य माध्यमेन पार्वती मुखस्य उपस्थितिं करोति, वर्णनं करोति। एवं यत्र प्रकृतस्य अप्रकृतार्थेन वर्णनं भवति, संभावना भवति, संभावना वर्तते, तस्याः मुखं कमलवत् नास्ति, सापि स्वमुखेन सरोवरस्थ छिन्नानां कमलानां पूर्तिं कथं कर्तुं शक्नोति इत्यपि न भवति खलु। मुखं शरीरे तिष्ठति, कमलं सरोवरे तिष्ठति, द्वौ अपि पदार्थौ भिन्नौ स्तः। अतः संभावना दृष्ट्या ऊर्ध्व कल्पना दृष्ट्या अत्र कवेः इदं तात्पर्यं पर्यवस्यति यद् सरोवरस्थ शोभा विहीनस्य कमलस्य परतया पार्वती मुखेन पूर्तिकरणम् इत्येव उत्प्रेक्षा वर्तते। एवं इदानीम् अत्र व्यतिरेकालंकारोऽपि वर्तते। आधिक्यम उपमेयस्य उपमानान् न्यूनता अथवा इति आलंकारिकैः व्यतिरेकालंकारः परिभाषितः। तत्र यत्र उपमानात् अथवा उपमानम् अपेक्षया उपमेये अत्युत्कर्षः भवति, उपमानस्य अपेक्षया उपमेये भूते पदार्थे अत्युत्कर्षः भवति, कविगत तात्पर्यं भवति, चमत्कारो वा भवति, तत्र व्यतिरेकः अलंकारः ध्वन्यति। अत्र उच्यते सामान्यं यत् पद्मान्तरं भवति कमलं तत्तु जले भवति, तुहिनवृष्ट्या च कुहरवृष्ट्या च अपहतं भवति, क्षीणं भवति खलु। पद्मान्तरस्य क्षीणत्वं कुहरवृष्ट्या संजातं भवति, किन्तु पार्वतीस्थं यद् मुखं तत्तु कुहरवृष्ट्या तुषारवृष्ट्या न मलिनं भवति। तो उपमानभूतस्य सरोवरस्थ मुखस्य अपेक्षया उपमेय भूते पार्वत्याः मुखे अर्थे चमत्कारः वर्तते, अत्युत्कृष्टः चमत्कारः इयानेव वर्तते यत्
अस्याः मुखं तु क्वचिदपि न म्लायति सरोवरस्थम अस्याः मुखपद्मं तु कदापि न म्लायति सरोवरस्थम पद्मं तु तुहिनेन क्षीयते मलिनीक्रियते एवं। तो उपमानं न्यूनतागता उपमाने न्यूनतागता तद् पद्मं तु तुहिनवृष्ट्यापि मलिनं भवति उपमेय उत्कर्षः आगतः। तो पार्वत्याः मुखपद्मं न म्लानं भवति इति अत्र अलङ्कारद्वयं प्रतिभासते। इदानीं व्याकरणदृष्ट्या विचारः क्रियते। सा निशी पद्म सुगन्धिना इति वर्तते खलु। पद्मत् शोभनः गन्धः यस्य स तत् पद्म सुगन्धि तेन पद्म सुगन्धिना। अत्र सुगन्धि इति पदं कथं भवति इति विषये विवक्षते। गन्धस्य उत्पूति सुरभिभ्यः इति सूत्रं वर्तते पाणिनीयं। तत्र किमस्ति उत् पूति सु सुरभि एतेषां पदानामपि वर्तमाने विद्यमानत्वे गन्ध शब्दस्य बहुव्रीहि समासे इकारः भवति। यथा गन्धशब्दस्य एतैः उक्तैः सर्वैः अपि शब्दैः यदि समासः भवति ऊर्ध्वः उद् नाम ऊर्ध्वः गन्धः यस्य सः उद्गन्धः भवेत्, किन्तु नैव उद्गन्धिः उद्गन्धि एवं भवति। एवमेव अत्र सुगन्धि अस्ति शोभनः गन्धः यस्य स सुगन्धि। अनेन सूत्रेण प्रवेपमानाधरपत्र शोभिना वर्तते प्रवेपमानं वर्तते अधरः एव पत्रम् अधरपत्रम् अधररूपं पत्रम् अधरपत्रं प्रवेपमानेन अधरपत्रेण शोभते शोभितुं शीलं यस्य तत् अधरपत्र शोभि। प्रवेपमानाधरपत्र शोभिना तृतीया याम् णिनि प्रत्ययः। अत्र अपाम् इति शब्दः तत्र काव्य ग्रन्थेषु प्रयोगस्थलानि तथा प्राप्तानि तस्य च प्रमाणम् अत्र उपस्थाप्यते। केवलम् अप् एव शब्दः बहुवचनान्तः अथवा अन्येपि शब्दाः बहुवचनान्तः नित्यं बहुवचनान्तः भवन्ति इत्यत्र प्रमाणं किम् उच्यते। आपः सुमनसो वर्षाः अप्सराः सिकताः समाः एते स्त्रियां बहुत्वेपि एकत्वेपि उत्तरत्रयम्। एवम् आपः सुमनसः वर्षाः समाः सिकताः अप्सरस् इति एते शब्दाः। तत्र अप् इति शब्दः वर्तते। एषः शब्दः स्त्रियां स्त्रीलिङ्गे बहुवचनान्तः। वर्षाः नित्यं बहुवचनं शब्दः। सुमनसः सुमनाः इति सुमनस् अस्ति सुमनः सुमनसि सुमनांसि एवं। पुनः अप्सराः अप्सरस् इति शब्दः चन्द्रमस् शब्दवत्, किन्तु एषः शब्दः स्त्रीलिङ्गे। सिकताः एषः शब्दः अपि स्त्रियां बहुवचने। समाः एषोऽपि शब्दः, किन्तु अन्ते ये त्रयः शब्दाः उक्ताः सिकताः समाः अप्सराः एतेषां क्वचित् एकवचनता अपि प्राप्यते इति कवेः आशय।
अत्र एवं श्लोकगतः आशयः भवति। अत्र उत्प्रेक्षालङ्कारः अपि स्पष्ट एव, व्यतिरेकालङ्कारोऽपि स्पष्ट एव, बहु किमपि अत्र नास्ति। एवं अद्यतनस्य श्लोकस्य आशयः प्रकटितः। अद्य 27तम श्लोक पर्यन्तं पार्वती यात्रा, तपस्या यात्रा अस्माभिः उररीकृता, ज्ञाता। उक्त निर्देशानुसारं मन्येऽहं यत् 30 श्लोकपर्यन्तमेव कुमारसम्भव महाकाव्यस्य पाठः अनुवर्तिष्यते। तदुत्तरं च एषः ग्रन्थः त्यक्ष्यते, अपरश्च ग्रन्थः आश्रीयते इति। आम्, अस्तु आचार्य, एतावदेव उक्त्वा विरमामि। धन्यवादः, सादरं श्रुतवद्भ्यः। प्रणमामि। अन्यः कोऽपि प्रश्नः अस्ति चेत् भवताम्? नास्ति गुरुः। क्यों अभी फिर ब्रेक लगा क्या? भाग जा तू, आँख लाल हो गई।